विश्वा भूतान्यावः प्राणावावः पशवापो नमापो मृतमापः सम्राडापो विराडापो स्मरणापो चन्दाकुष्यापो ज्योतिकुष्यापो जोगुष्यापः सत्यवापः सर्वा देवतापो भोद्भवसुरापो गंगे जमुने कृष्णा गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेऽस्मिन् सन्निधिं कुरु कावेरी तुंगभद्रा च कृष्णवेणी च गौतमी भागीरथी च विख्याता स्मरेत् पुण्डरीकाक्षं समाख्याभ्यन्तरश्रुतिः पुण्डरीकाक्षाय नमः गणपतये नमः ध्यायामि आवाहयामि आसनं समर्पयामि हस्तयोः अर्घ्यं पादयोः पाद्यं समर्पयामि शिरसि स्नानम् आपोहिष्टामयो भवः स्नानभोज्ये दधातनः महेरणाय चक्षसे यवस्वतमोरसस्तस्य भाजेते नीलुदलण्डि यवस्वतमोरसस्तस्य भाजेते हनः उशते रोमातरः तस्मान्सुदगाः भुजमानाभिचन्द्रावृतवेनो हिरण्याभ्यस्वानधिनो देवसोमा महागणपतये नमः वस्त्रं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेः